विरचित उपदेशामृत विनियोगः वाचो वेगम् मनसः क्रोध वेगम् जिह्वा वेगमुदरोपस्थ वेगम् एतान् वेगान्यो विषहेत धीरः सर्वामपि मां पृथिवीं सशिष्यात् अत्याहारः प्रयासश्च प्रजल्पो नियमाग्रहः जनसङ्गश्च लौल्यं च षड्भिर्भक्तिर्विनश्यति उत्साहान्निश्चयाद्धैर्यात्तत्कर्म प्रवर्तनात् सङ्गत्यागात् सतो वृत्तेः षड्भिर्भक्तिः प्रसिद्ध्यति ददाति प्रतिघृह्णाति गुह्यमाख्याति पृच्छति भुङ्क्ते भोजयते चैव षड्विधम् प्रीतिलक्षणम् कृष्णेति यस्य गिरितम् मनसा ध्रियेत दीक्षास्ति चेत् प्रणतभिश्च भजन्तमीशम् शुश्रूषया भजन विज्ञमनन्यमन्यनिन्दादिशून्यहृदमीप्सितसङ्गलभ्या दृष्टैः स्वभावजनितैर्वपुषश्च दोषैः न प्राकृतत्वमिह भक्तजनस्य पश्येत् गङ्गाभसाम् न खलु उद्बुदफेन पङ्कैः ब्रह्मद्रवत्वमपगच्छति नीरधर्मैः स्यात्कृष्णनामचरितादिसिताप्यविद्यापित्तोपतप्तरसनस्य न रोचिकानु किं त्वादरादनुदिनम् खलु सैव जुष्टा स्वाद्विक्रमाद्भवति तद्गदमूलहन्त्री तन्नामरूपचरितादिसुकीर्तनानुस्मृत्योः क्रमेण रसना मनसि नियोज्य तिष्ठन् व्रजे तदनुरागि जनानुगामी कालम् नयेदखिलमित्युपदेशसारम् वैकुण्ठार्जनितो वरा मधुपुरी तत्रापि रासोत्सवाद् वृन्दारण्यमुदारपाणिरमणा तत्रापि गोवर्धन राधाकुण्डमिहापि गोकुलपतेः प्रेमामृताप्लावनात् कुर्यादस्य विराजतो गिरितटे सेवां विवेकीनक कर्मेभ्यः परितो हरेः प्रियतया व्यक्तिम् ययुर्ज्ञानिन तेभ्यो ज्ञानविमुक्तभक्तिपरमाः प्रेमैकनिष्ठास्तत तेभ्यस्ताः पशुपालपङ्कजदृशस्ताभ्योऽपि साराधिका प्रेष्ठा तद्वदीयम् तदीयसरसि ताम् नाश्रये कः कृती कृष्णस्योच्चैः प्रणयवसतिः प्रेयसीभ्योऽपि राधाकुण्डम् चास्या मुनिभिरभितस्तादृगेव व्यधायि यत्प्रेष्ठैरप्यलमसुलभम् किम् पुनर्भक्तिभाजाम् तत्प्रेमेदम् सकृदपि सरः स्नातुराविष्करोति हरे कृष्ण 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 हरे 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 राम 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 हरे हरे